हिरण्यवर्णाः शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः अग्नीया गर्भन्दधिरे विरूपास्तान आपश्यग्स्यो नाभवन्तु या सागं राजा वरुणो याति मध्ये सत्यानृते अवपश्यन् जनानाम् मधुश्च्युतश्चुचयो याः पावकास्तान आपश्यग्स्यो नाभवन्तु या सा आं देवादिविकृण्वन्ति भक्ष्यं या अन्तरिक्षे बहुधा भवन्ति याः पृथिवीं पयसोन्दन्ति शुक्रास्तान आपश्यग्स्यो नाभवन्तु शिवेन मा चक्षुषा पश्यतापशिवया तनुवोपस्पृशतत्वचं मे सर्वागुम् अग्नीगुं रप्सुषदोहुवे वो मयि वर्चो बलमोजो निधत्ता पवमानस्सुवर्जनः पवित्रेण विचर्षणिः यः पोता स पुनातु मा पुनन्तु मा देवजनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीत्यत अग्ने क्रत्वा क्रतुगुम्रनु यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे उभाभ्या आं देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्या गात यस्यै बह्वीस्तनुवो वीतपृष्ठाः तया मदन्तः सदमाद्येषु वयग्स्यामपतयोरयीणाम् वैश्वानरो रश्मिभिर्मा पुनातु वातः प्राणेने शिरोमयो भूः ध्यावा पृथिवीपयसापयोभिः रतावरी यज्ञिये मा पुनीताम् बृहद्भिः सवितस्त्रभिः वरशिष्ठैर्देवमन्मभिः अग्ने दक्षैः पुनाहि मा येन देवा अपुनता येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरत्येति ऋषिभिः संमृतगुम्रसम् सर्वगुं सपूतमश्नाति स्वदितं मातरिश्वना पावमानीर्यो अध्येति
rishibhis samritagum rasam tasmai saraswati duhe kshiragam sarpir madhudakam pavamani swastyayanihi sudugahi payasvatihi rishibhis samhrato rasaha brahmane swamritagum hitam pavamanir dishantunaha imam lokamato amum kaman samardhayantunaha devir devai samabrataha pavamani swastyayanihi sudughahi kritaschutaha rishibhis samrato rasaha brahmane swamritagum hitam yena devah pavitrena atmanam punate sada tena sahasradharena pavamanyah punantuma prajapatyam pavitram shatodhyamagum hiranmayam tena brahmavido vayam putam brahma punimahe indrasuniti sahama punatu somasvastya varunas samichaha yamo raja apramrana vispunatu ma jataveda murjayantya punatu bhurbhuvasuvaha tachayoravranimahe gatunyajnaya gatunyajnapataye daivi swastirastunaha swastirmanushebhyaha urdvanjigatu bheshajam Shanno astu dvipade shanchatushpade Om shanti shanti shanti.